मकारान्तः पुल्लिङ्गः इदं शब्दः। मकारान्तः पुल्लिङ्गः इदं शब्दः। अयम् अयम् इमौ इमौ इमे इमे इमम् इमम् इमौ इमौ इमान् इमान् अनेन अनेन आभ्याम् आभ्याम् एभिः एभिः अस्मै अस्मै आभ्याम् आभ्याम् एभ्यः एभ्यः अस्मात् अस्मात् आभ्याम् आभ्याम् एभ्यः एभ्यः अस्य अस्य अनयोः अनयोः येषाम् येषाम् अस्मिन् अस्मिन् अनयोः अनयोः येषु येषु अयम् इमौ इमे अयम् इमौ इमे अयम् इमौ इमे इमम् इमौ इमान् इमम् इमौ इमान् इमम् इमौ इमान् अनेन आभ्याम् एभिः अनेन आभ्याम् एभिः अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मै आभ्याम् एभ्यः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्य अनयोः येषाम् अस्य अनयोः येषाम् अस्मिन् अनयोः येषु अस्मिन् अनयोः येषु अस्मिन् अनयोः येषु अयम् इमौ इमे इमम् इमौ इमान् अयम् इमौ इमे इमम् इमौ इमान् अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु अस्मिन् अनयोः येषु अस्मिन् अनयोः येषु अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु अस्मिन् अनयोः येषु अस्मिन् अनयोः येषु मकारान्तः पुल्लिङ्गः इदं शब्दः अयम् इमौ इमे इमम् इमौ इमान् अनेन आभ्याम् एभिः अस्मै आभ्याम् एभ्यः अस्मात् आभ्याम् एभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु